देवी अष्टकम्। महादेवीं महाशक्तिं भवानीं भववल्लभां भवार्तिपञ्चनगरीं वन्दे त्वां लोकमातरं। भक्तप्रियां भक्तिगम्यां भक्तानां कीर्तिवर्तिकां भवप्रियां सतीं देवीं वन्दे त्वां भक्तवत्सलाम्। अन्नपूर्णां सदापूर्णां पार्वतीं पर्वपूजितां महेश्वरीं वृषारूढां वन्दे त्वां परमेश्वरीं। कालरात्रिं महारात्रिं मोहरात्रिं जनेश्वरीं शिवकान्तां शम्भुशक्तिं वन्दे त्वां जननीमुमां। जगत्कर्त्रीं जगद्धात्रीं जगत्संहारकारिणीं मुनिभिः संस्तुतां भद्रां वन्दे त्वां मोक्षदायिनीं। देवदुःखहरामम्बां सदा देवसहायकां मुनिदेवैः सदा सेव्यां वन्दे त्वां देवपूजितां। त्रिनेत्रां शङ्करीं गौरीं भोगमोक्षप्रदां शिवां महामायां जगद्बीजां वन्दे त्वां जगदीश्वरीं। शरणागतजीवानां सर्वदुःखविनाशिनीं सुखसम्पत्करां नित्यं वन्दे त्वां प्रकृतिं पराम्। इति श्रीपरमहंसपरिव्राजकाचार्य श्री आदिशङ्करभगवत्पादाचार्य विरचितं श्रीदेवी अष्टकं सम्पूर्णम्।